ह्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सरजनं नचामनय स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सरजनं नचामनय स्वाहा। मुद्रा के लिए सबको पूजिए आज काम जरूरी है। क्या बीज मंत्र ये होना चाहिए? ये तो बुद्ध के लिए, क्यों सबसे पहले कम से कम बुद्धि का दीपक लगाना पड़ता है, इससे आगे दिल शुद्ध हो जाएंगे, ठीक है। और कैसा बुद्धि, कैसा दीपक का बुद्धि लगाने के लिए कर्म योग और भक्ति योग दोनों एक ही है, ठीक है। ॐ ब्रह्म ह्रीं ह्रीं स्वाहा बुधय नमः। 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 ॐ रं ह्रीं ह्रीं स्वाहा सुरय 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 नमः। ॐ प्रं ह्रीं ह्रीं स्वाहा शनैश्चराय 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 नमः। ॐ ग्रं ग्रीं ग्रीं स्वाहा गुरवे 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 नमः। ॐ द्रं द्रीं द्रूं स्वाहा शुक्राय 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 नमः। ॐ श्रं श्रीं श्रीं स्वाहा चन्द्राय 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 नमः। ॐ क्रं क्रीं क्रीं स्वाहा भूमय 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 नमः। ॐ ब्रीं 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 स्वाहा राहवे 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 नमः। ॐ श्रं श्रीं श्रीं स्वाहा केतवे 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 नमः। ॐ श्री बीजासन्नुग्रादिसयन्त्रं तद्देके च। ॐ श्रीबीजसन्नुग्रविषयन्त्रं तद्विकेच। ॐ श्रीबीजसन्नुग्रविषयन्त्रं तद्विकेच। ॐ श्रीबीजसन्नुग्रविषयन्त्रं तद्विकेच। ॐ श्रीशमुण्ड नुग्रविषयन्त्रं हमयद्विकेच। ॐ श्रीशमुण्ड नुग्रविषयन्त्रं हमयद्विकेच। ॐ श्रीशमुण्ड नुग्रविषयन्त्रं हमयद्विकेच। ॐ श्रीशमुण्ड नुग्रविषयन्त्रं हमयद्विकेच। फिर किसी मंत्र में कैसा होना चाहिए, ये भाव होना चाहिए, ये मतलब तो स्वाद होना, ठीक है। जो महामंत्रम सत्य प्रेम बोलना पड़ता है, किसी देश, किसी भाषा, किसी जात जरूर तो आ सकते, जो करने वाले इसी में तो जानते, ठीक है जी। शिवोहम।